Your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in, hold it there. Om. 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 ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं प्राणान् नमो भगवते पुरुषाय तुभ्यम्। ॐ श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। Pranams to the Lord, pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in Balakanda. We have started the second chapter last week and we have seen first 20 mantras. We have come and stopped at Sobhishekam tatah kritva tirthe tasmin yatha vidhe tamev chintayan upavartata vai munihi. We will continue from there. It is the seventh day since the Prana Pratishtha, and on the eve of Prana Pratishtha last week, we had commenced this beautiful chapter. We continue from there and we celebrate Ayodhya, the week, the first week that is completed today. So those who want to volunteer, please raise hands, and I hope you have read the meanings and you've come, so you know where the context and what we are. Okay, Padmaji and Dhanush, 21st. Bharadwajastatah shishyah. Bharadwajastatah shishyah. Bharadwajastatah. Not ba, bha, bha Mahaprana. Bharadwajastatah shishyah. So not to say tatah, sha is there, so visarga will become sha. Tatah shishyah. Bharadwajastatah shishyah. Very good. Vinita shrutavan guroho. Vinita. विनीतः श्रुतवान् गुरोः। विनीतश्रुतवान् गुरोः। Vinitash cannot say because ni is dirgha. Guroh cannot say because gu is hrasva. So the small and the long sound, we have to be specific. V is short, Vini, ni is long, so we hold that longer. Vinita shrutavan guroho, guroho, gu, you hold short, guro, and come and spend time on ro, because O, A, I, O, a permanent dirgha sound. Guroho. So all that tune adjustment will come and happen in ro. Vinita shrutavan guroho. विनीतश्रुतवान् गुरोः गुरोः। Yeah, so not to say shrutavan because shru is hrasva. Shrutavan guroho. श्रुतवान् गुरोः। Kalasham purnamadaya. कलशं पूर्णमादाय। कलशं पूर्णमादाय। पृष्ठतोऽनुजगामः। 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 So not to say prushta, you have to say prushtha. Ta is in tomato, and ta you put out with more air, it's called Mahaprana, it will become tha. Prushtato. पृष्ठतोऽनुजगामः। पृष्ठतोऽनुजगामः। पृष्ठतो पृष्ठ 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 ठ ह पृष्ठतोऽनुजगामः। Very good. भरद्वाजस्ततः शिष्यः विनीतः श्रुतवान् गुरोः। भरद्वाजस्ततः शिष्यः विनीतः श्रुतवान् गुरोः। विनीतस्नो सकार नो शकार। विनीतः श्रुतवान् गुरोः। विनीतः श्रुतवान् गुरोः। भरद्वाजस्ततः शिष्यः विनीतः श्रुतवान् गुरोः। Very good. कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। Good. कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। भरद्वाजस्ततः शिष्यः विनीतः श्रुतवान् गुरोः। कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। Very good. भरद्वाजस्ततः शिष्यः विनीतः श्रुतवान् गुरोः। कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। Excellent, Dhanush. Fantastic. What a change. Lovely. Well done. भरद्वाजस्ततः शिष्यः विनीतः श्रुतवान् गुरोः। कलशं पूर्णमादाय पृष्ठतोऽनुजगामः। Continue. So sappravishya, that's called dvitva. Sap. One extra half per we will give. Pra is a conjunct. Previous sound is a hrasva sound. Sa, a is a hrasva. Sapravi. So it's a dvitva. Sa is a dvitva. Sapravishyashram-padam. Sapravishyashram-padam. Sapravishyasam-pradam. Shrama padam, not pradam. Shra, not sra. Sapravishyashram-padam. Correct. शिष्येण सह धर्मवेत्। शिष्येण सह धर्मवित्। शिष्येण सह धर्मवित्। उपविष्टः तथाश्चान्याः। उपविष्टश्च कथाश्चान्यः। चान्याः। उपविष्टश्च कथाश्चान्याः। उपविष्टश्च उपविष्टः कथाश्चान्याः। उपविष्टः कथाश्चान्याः। उपविष्टः कथाश्चान्याः। Very good. चकार रध्यान र is a द्वित्वा। चकार ध्यानमास्थितः। चकारश्न चकार ध्यान। चकारध्यानमास्थितः। चकारध्यानमस्थितः। Correct. सप्रविश्याश्रमपदं शिष्येण सह धर्मवेत्। सप्रविश्याश्रमपदं शिष्येण सह धर्मवित्। सप्रविश्याश्रमपदं शिष्येण सह धर्मवित्। उपविष्टः कथाश्चान्याः चकार ध्यानमास्थितः। उपविष्टः कथाश्चान्याः चकार ध्यानमास्थितः। उपविष्टः कथाश्चान्याः चकार कथाश्चान्याः कथाश्चान्याः च अल्पप्राण। उपविष्टः कथाश्चान्या उपविष्टः कथाश्चान्याः। उपविष्टः कथाश्चान्याः चकारध्यानमास्थितः। सप्रविश्याश्रमपदं शिष्येण सह धर्मवित्। उपविष्टः कथाश्चान्याः चकारध्यानमास्थितः। सप्रविश्याश्रमपदं शिष्येण सह धर्मवित्। उपविष्टः कथाश्चान्याः चकारध्यानमास्थितः। चकार चकार। चकारध्यानमास्थितः। Very good. सप्रविश्याश्रमपदं शिष्येण सह धर्मवेत्। उपविष्टः कथाश्चान्याः चकारध्यानमास्थितः। आजगाम ततो ब्रह्मा। ब्रह्मा, not Brahma, Brahma. आजगाम ततो ब्रह्मा। आजगाम ततो ब्रह्मा। लोककर्ता स्वयं प्रभुः। लोककर्ता स्वयं प्रभुः। लोककर्ता स्वयं प्रभुः। चतुर्मुखो महातेजा। चतुर्मुखो महातेजा। चतुर्मुखो महातेजा। द्रष्टुन्तं मुनिपुङ्गवम्। द्रष्टुं तं मुनिपुङ्गवम्। द्रष्टुं तं मुनिपुङ्गवम्। आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः। आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः। आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः। चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम्। चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम्। चतुर्मुखो Chaturmukho, turmukho, because tu mu are short sound, not turmukho. चतुर्मुखो महातेजा। Again. Chatur Don't press tu. Chaturmukho. चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम्। Muni Pungava, the great amongst all the munis. Pungava, Shrestha. Ajagama tato Brahma lokakarta swayam prabhuh chaturmukho mahateja drashtum tam muni pungavam Valmiki rathatan drishtva. Valmiki rathatan drishtva. Valmiki rathatam Ratha Mahaprana. Valmiki rathatam drishtva. Tan drishtva. Anuswaras nakara. Valmiki rathatan drishtva. Kha no? Tan drishtva. Valmiki rathatan drishtva. Valmiki mi dirgha. Valmiki rathatan drishtva. Ki rasa. Valmiki ratha. Valmiki ratan. Valmiki ratha. Ratha. Mahaprana tha. Valmiki rathatan drishtva. Very good. Sahasotthaya vagyatah. Sahasotthaya vagyatah. Sahasotthaya vagyatah. Pranjalih prayato bhutva. Pranjalih prayato bhutva. Pranjalih prayato bhutva. Tasthau paramavismitah. Tasthau paramavismitah. Tasthau paramavismitah. Valmiki rathatan drishtva sahasotthaya vagyatah. Valmiki rathatan drishtva sahasotthaya vagyatah. Valmiki rathatan drishtva sahasotthaya vagyatah. Pranjalih prayato bhutva tasthau paramavismitah. Pranjalih prayato bhutva tasthau paramavismitah. Pranjalih prayato bhutva tasthau paramavismitah. Valmiki rathatan drishtva sahasotthaya vagyatah. Pranjalih prayato bhutva tasthau paramavismitah. Valmiki rathatan drishtva sahasotthaya vagyatah. Pranjalih prayato bhutva tasthau paramavismitah. Excellent. Well done. Well done. Very well done. Valmiki rathatan drishtva sahasotthaya vagyatah. Pranjalih prayato bhutva Tasthau Paramavismitaha. Sajiv ji, Radha Krishnan ji, Pujayamasa Tandevam. पूजयामास तन्देवम्। पूजयामास तन्देवम्। पाद्यार्घ्यासनवन्दनैः। पाद्याध्यासनवन्दनैः। पाद्याध्यासनवन्दनैः। प्रणम्य विधिवच्चैनम्। प्रणम्य विधिवच्चैनम्। प्रणम्य विधिवच्चैनम्। पृष्ट्वा चैव निरामयम्। पृष्ट्वा चैव निवामयम्। निरा ओके, पृष्ट्वा चैव निरामयम्। निरामय, ओके, पृष्ट्वा चैव निरामयम्। I've got something else on the book, sorry. Yeah. Well, okay, what is there in the book? In this notes, it is Prishtva Namayam Avyayam. Okay. So Prishtva Chaiva Niramayam, that he Okay. first he did Pujayamasa, Padarghya and Asanam and Vandana. He has received him with all the Namaskaras, Vandanas and Achamaniya, everything he has done. And then Pranamya Vidhivat, as according to the Vidhi, he has bowed down to him. And then Prishtva Niramayam. He has asked how he is and all of his welfare, Niramayam, that he is well, right? And so Kushala. So he asked about, he inquired about his well-being, Niramayam, Prishtva Chaiva Niramayam. Prishtva Chaiva Niramayam. Okay. पूजयामास तन्देवं पाद्यार्घ्यासनवन्दनैः। पूजयामास तन्देवं पाद्याध्यासनवन्दनैः। पूजयामास तन्देवं पाद्याध्यासनवन्दनैः। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। पूजयामास तन्देवं पाद्यार्घ्यासनवन्दनैः। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। पूजयामास तन्देवं पाद्यार्घ्यासनवन्दनैः। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। पूजयामास तन्देवं पाद्यार्घ्यासनवन्दनैः। प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम्। अथोपविश्य भगवान्। अथोपविश्य भगवान्। अथोपविश्य भगवान्। आसने परमार्चिते। आसने परमार्चिते। आसने परमार्चिते। वाल्मीकये च ऋषये। वाल्मीकये च ऋषये। वाल्मीकये च ऋषये। सन्दिदेशासनन्ततः। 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 अथोपविश्य भगवान् आसने परमार्चिते। अथोपविश्य भगवान् आसने परमार्चिते। अथोपविश्य भगवान् आसने परमार्चिते। वाल्मीकये च ऋषये। सन्दिदेशासनं ततः। वाल्मीकये च ऋषये सन्दिदेशासनं ततः। वाल्मीकये च ऋषये सन्दिदेशासनं ततः। अथोपविश्य भगवान् आसने परमार्चिते वाल्मीकये च ऋषये सन्दिदेशासनं ततः। अथोपवश्य भगवान् आसने परमार्चिते वाल्मीकये च ऋषये सन्दिदेशासनं ततः। Good. अथोपविश्य भगवान् आसने परमार्चिते वाल्मीकये च ऋषये सन्दिदेशासनं ततः. Next four verses are there, which we will do all together one after another. Brahmana samanudnyatah. ब्रह्मणा समनुज्ञातः। ब्रह्मणा समनुज्ञातः। सोऽप्युपाविशदासने। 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 उपविष्टे तदा तस्मिन्। उपविष्टे तदा तस्मिन्। उपविष्टे तदा तस्मिन्। साक्षाल्लोकपितामहे। साक्षाल्लोकापितामहे। लोका नो लोक। साक्षाल्लोकपितामहे। साक्षाल्लोकपितामहे। तद्गतेनैव मनसा। तद्गतेनैव मनसा। तद्गतेनैव मनसा। वाल्मीकिर्ध्यानमास्थितः। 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 पापात्मना कृतं कष्टं। पापात्मना कृतं कष्टं। पापात्मना कृतं कष्टं। वैरग्रहणबुद्धिना। वैरग्रहणबुद्धिना। वैरग्रहण वैर is it द्वित्व? वैरग्रहण। वैरग्रहण रग्रहण र is a द्वित्व। वैरग्रहणबुद्धिना। बुद्धि ध महाप्राण। वैरग्रहणबुद्धिना। यत्तादृशं चारुरवम्। यस्तादृशं चारुरवम्। स is not there. यत्तादृशं। यत्तादृशं चारुरवम्। यत्तादृशं चारुरवम्। चारुरवम्। यत्तादृशं चारुरवम्। क्रौञ्चौ हन्यादकारणात्। क्रौञ्चौ ह्वन्यादकारणात्। क्रौञ्चौ हन्यादकारणात्। शोचन्नेव पुनः क्रौञ्चीम्। शोचन्नैव मुहुर् is what? Sorry. Yeah, शोचन्नेव पुनः पुनः क्रौञ्चीम्। शोचन्नेव पुनः क्रौञ्चीम्। पुनः क्रौञ्चीम्। पुनः। शोचन्नेव पुनः क्रौञ्चीम्। शोचन्नेव पुनः क्रौञ्ची। उपश्लोकमिमं जगौ। उपश्लोकमिमं जगौ। उपश्लोकमिमं जगौ। पुनरन्तर्गतमना। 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 भूत्वा शोकपरायणः। भूत्वा शोकपरायणः। भूत्वा शोकपरायणः। तमुवाच ततो ब्रह्मा। तमुवाच ततो ब्रह्मा। तमुवाच ततो ब्रह्मा। प्रहसन् मुनिपुङ्गवम्। प्रहसन् मुनिपुङ्गवम्। प्रहसन् मुनिपुङ्गवम्। ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने। ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने। ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने। उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे। उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे। साक्षाल्लोक आकी मात्रा। साक्षाल्लोकपितामहे। उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे। तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः। तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः। तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः। पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना। पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना। पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना। यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात्। यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात्। यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात्। शोचन्नेव पुनः क्रौञ्चीम् उपश्लोकमिमं जगौ। शोचन्नेव पुनः क्रौञ्चीम् उपश्लोकमिमं जगौ। शोचन्नेव पुनः क्रौञ्ची उपश्लोकमिमं जगौ। पुनरन्तर्गतमना भूत्वा शोकपरायणः। पुनरन्तर्गतमना भूत्वा शोकपरायणः। पुनरन्तर्गतमना भूत्वा शोकपरायणः। तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्। तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्। तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्। ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने। उपविष्टे तदा तस्मिन् सर्वलोकपितामहे। तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः। पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना। यतादृशं चारुरवं क्रौञ्चं हन्यादकारणात्। शोचन्नेव पुनः क्रौञ्चीम् उपश्लोकमिमं पुनः। पुनरन्तर्गतमना भूत्वा शोकपरायणः। तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्. Your Ramayana copy is from which? Yes, this IIT Kanpur. There are many mistakes here actually. Yeah, there are different words. Yeah. Okay, fine. What I will do, maybe I should just give you the Gita Press thing and I'll post it for you. Yeah, I've got the books, but they are in the post. They are coming down. So okay, right. Okay, then it's matter of just few days. Okay. Brahmana samanujnatah सोऽप्युभा विशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गदेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यत्तादृशं चारुरवं क्रौञ्जं हन्यादकारणात् शोजन्येव पुनः क्रौञ्जी उपश्लोकमिमं जगौ पुनरन्तर्गतमना भूत्वा शोकपारा पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्. ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यत्तादृशं चारुरवं क्रौञ्चौ हन्यादकारणात् शोचन्नेव पुनः क्रौञ्चीम् उपश्लोकमिमं जगौ पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवम्. Nikhilaji, you are alone or Shri Hariji is also with you? I'm alone, Varshaji. Okay. So Nikhilaji, Binaji. श्लोक एवास्त्वयं बद्धः. श्लोक एवास्त्वयं बद्धः. श्लोक एवास्त्वयं बद्धः. नात्र कार्या विचारणा. नात्र कार्या विचारणा. नात्र कार्या विचारणा. मच्छन्दादेव ते ब्रह्मन्. मच्छन्दादेव ते ब्रह्मन्. मच्छन्दादेव ते ब्रह्मन्. प्रवृत्तेयं सरस्वती. प्रवृत्तेयं सरस्वती. प्रवृत्तेयं सरस्वती. श्लोक एवास्त्वयं बद्धः नात्र कार्या विचारणा. श्लोक एवास्त्वयं बद्धः नात्र कार्या विचारणा. श्लोक एवास्त्वयं बद्धः नात्र कार्या विचारणा. मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती. मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती. मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती. श्लोक एवास्त्वयं बद्धः। नात्र कार्या विचारणा। मच्छन्दा देवते ब्रह्मन् प्रवृत्तेयौ सरस्वती। श्लोक एवास्त्वयं बद्धः नात्र कार्या विचारणा। मच्छन्दा देवते ब्रह्मन् प्रवृत्तेयौ सरस्वती। श्लोक एवास्त्वयं बद्धः नात्र कार्या विचारणा। मच्छन्दा देवते ब्रह्मन् प्रवृत्तेयं सरस्वती। रामस्य चरितं कृत्स्नम्। रामस्य चरितं कृत्स्नम्। रामस्य चरितं कृत्स्नम्। कुरुत्वमृषि सत्तम। कुरुत्वमृषि सत्तम। कुरुत्वमृषि सत्तम। धर्मात्मनो भगवतः। धर्मात्मनो भगवतः। धर्मात्मनो भगवतः। लोके रामस्य धीमतः। लोके रामस्य धीमतः। लोके रामस्य धीमतः। रामस्य चरितं कृत्स्नं कुरुत्वमृषि सत्तम। रामस्य चरितं कृत्स्नं कुरुत्वमृषि सत्तम। रामस्य चरितं कृत्स्नं कुरु त्वं ऋषि सत्तम। धर्मात्मनो भगवतः लोके रामस्य धीमतः। धर्मात्मनो भगवतः लोके रामस्य धीमतः। धर्मात्मनो भगवतः लोके रामस्य धीमतः। रामस्य चरितं कृत्स्नं कुरु त्वमृषि सत्तम। धर्मात्मनो भगवतः लोके रामस्य धीमतः। रामस्य चरितं कृत्स्नं कुरु त्वं ऋषि सत्तम। धर्मात्मनो भगवतः लोके रामस्य धीमतः। रामस्य चरितं कृत्स्नं कुरु त्वमृषि सत्तम। धर्मात्मनो भगवतः लोके रामस्य धीमतः। Next three verses together. वृत्तं कथय धीरस्य। वृत्तं कथय धीरस्य। वृत्तं कथय धीरस्य। यथा ते नारदाच्छ्रुतम्। यथा ते नारदाच्छ्रुतम्। यथा ते नारदाच्छ्रुतम्। रहस्यं च प्रकाशं च। रहस्यं च प्रकाशं च। रहस्यं च प्रकाशं च। यद्वृत्तं तस्य धीमतः। यद्वृत्तं तस्य धीमतः। यद्वृत्तं तस्य धीमतः। रामस्य सह सौमित्रे। रामस्य सह सौमित्रे। रामस्य सह सौमित्रे। राक्षसानां च सर्वशः। राक्षसानां च सर्वशः। राक्षसानां च सर्वशः। वैदेह्याश्चैव यद्वृत्तम्। वैदेहाश्चैव यद्वृत्तं। ह्याश्चैव। वैदेह्याश्चैव। वैदेह्याश्चैव यद्वृत्तं। वैदेह्याश्चैव यद्वृत्तम् प्रकाशं यदि वारहः। प्रकाशय्यदि वारहः। प्रकाशय्यदि वारहः। तच्चाप्यविदितं सर्वं तच्चाप्यविदितं सर्वं तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। विदितं ते भविष्यति। विदितं ते भविष्यति। न ते वागनृता काव्ये न ते वागनृता काव्ये न ते वागनृता काव्ये काचिदत्र भविष्यति। काचिदत्र भविष्यति। काचिदत्र भविष्यति। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम्। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम्। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम्। रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः। रहस्यं च प्रकाशं च यद्वृत्तन्तस्य धीमतः। रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारहः। वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारहः। वैदेह्याश्चैव यद्वृत्तं प्रकाशय्यदि वारहः। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। न ते वागनृता काव्ये काचिदत्र भविष्यति। न ते वागनृता काव्ये काचिदत्र भविष्यति। न ते वागनृता काव्ये काचिदत्र भविष्यति। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम्। रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। वैदेह्याश्चैव यद्वृत्तं प्रकाशय्यदि वारहः। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। न ते वागनृता काव्ये नृता वागनृता न ते वागनृता काव्ये न ते वागनृता नृता काव्ये न न नृता न ते नृता। वागनृता न ते वागनृता काव्ये काचिदत्र भविष्यति। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतम्। रहस्यं च प्रकाशं च। यद्वृत्तं तस्य धीमतः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वारहः। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। न ते वागनृता काव्ये काचिदत्र भविष्यति। वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः। रामस्य सह सौमित्रे राक्षसानां च सर्वशः। वैदेहाश्चैव यद्वृत्तं प्रकाशं यदि वारहः। तच्चाप्यविदितं सर्वं विदितं ते भविष्यति। न ते वागनृता काव्ये काचिदत्र भविष्यति। Lalita ji. Shobha ji was there? No, Not Rajeshwari. Sorry? My video is not working. Is it okay? Video is not working. Okay, fine. Rajiv Vishwanath ji, your video is working? Okay, let's move you on. Shobha ji, you are also there? I saw your hand raised and then it's gone. I'm here. You are there. Okay. Okay. So three of you, we will take the last three. Oh, there are some more hands coming up. Last one. See what happens when you raise your hands towards the end. I distribute the verses accordingly. Okay, then Shobha ji and Lalita ji, I will take you in the next. I'll do next class. Oh, should I do next class? Do you No, want to no, do? no, not for you. Okay. No, no, no. Okay. Another one, because there were one hand, then two you were there, then Shobha ji came in, but then Lalita ji also. So now we will take Shobha ji, Lalita ji in the next verses. First verses we will have with Lalita ji, Lalita Balasubramaniam ji and Raja ji. Kuru Rama katham punyam. Kuru Rama katham punyam. Kuru Rama katham punyam. Shlokabaddha manoramam. Shlokabaddha manoramam. Shlokabaddham manoramam. Yavat sthasyanti girayah. Yavat sthayanti girayah. Yavat sthayanti girayah. Sthayanti, you are saying sthasyanti. Yavat sthasyanti girayah. Yavat sthasyanti girayah. Good. Saritascha mahitale. Saritascha mahitale. Saritascha mahitale. Tavat Ramayana katha. Tavat Ramayana katha. Tavat Ramayana katha. Lokeshu pracharishyati. Lokeshu pracharishyati. Lokeshu pracharishyati. Rishyati. Yeah, you were correct. Lokeshu pracharishyati. Yavad ramasya cha katha. Yavad ramasya cha katha. Yavad ramasya cha katha. Tvatkrita pracharishyati. Tvatkrita pracharishyati. Tvatkrita pracharishyati. Tavadurdhvamadhaschatvam. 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 Mallokeshu nivasyasi. Nivasyasi. मल्लोकेषु निवत्स्यसि। मल्लोकेषु निवत्स्यसि। इत्युक्त्वा भगवान् ब्रह्मा। इत्युक्त्वा भगवान् ब्रह्मा। इत्युक्त्वा भगवान् ब्रह्मा। तत्रैवान्तरधीयत। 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 ततः स शिष्यो भगवान्। ततः स शिष्यो ततः स शिष्यो भगवान्। मुनिर्विस्मयमाययौ। मुनिर्विस्मयमाययौ। Muni, all short sounds, Lalita ji. Munir is मुनिर्विस्मयमाययौ। happening, right? Munir is not there. Munir Vismaya Mu Ni V all short. मुनिर्विस्मयमाययौ। मुनिर्विस्मयमाययौ। We'll take one more along with this. Tasya shishyas sarve. तस्य शिष्यास्ततः सर्वे। तस्य शिष्यास्ततः सर्वे। जगुश्लोकमिमं पुनः। जगुश्लोकमिमं पुनः। जगुश्लोकमिमं पुनः। मुहुर्मुहुः प्रीयमाणाः। मुहुर्मुहुः प्रीयमाणाः। प्रिय प्रिदीर्घ। मुहुर्मुहुः प्रीयमाणाः। मुहुर्मुहुः प्रीयमाणाः। प्राहुश्च भृशविस्मिताः। प्राहुश्च पृषविस्मिताः। प्राहुश्च भृशविस्मिताः। कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम्। कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम्। कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम्। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले। तावद् रामायणकथा लोकेषु प्रचरिष्यति। तावद् रामायणकथा लोकेषु प्रचरिष्यति। तावत् रामायणकथा लोकेषु प्रचरिष्यति। यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति। यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति। यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति। तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि। तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि। तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि। इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत। इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत। इत्युक्त्वा भगवान् ब्रह्मा ब्रह्मा करेक्ट् राइट? Yeah, Brahma. इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। This time we have actually now only the original tune came into my mind. We were supposed to do. It's coming in my mind, but it's again. Guru Rama Katham Shloka. Okay, it has gone again. Doesn't matter. Go for the full verse. One more verse is there, no? Oh, yeah. तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः। तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः। तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायणकथा लोकेषु प्रसरिष्यति यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवस्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। तस्य शिष्याः ततः सर्वे जगुश्लोकमिमं पुनः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिता मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। Sorry, ma'am. No, it's good only. कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायणकथा लोकेषु प्रचरिष्यति यावत् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावद्धूर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। Well done. That tune, no, which we have for Ramayana. Guru Rama Katham Punyam Shlokabaddham Manoramam Yavat Sthasyanti Girayah Saritascha Mahitale Tavad Ramayana Katha Lokeshu Pracharishyati Yavad Ramasya Cha Katha Tvatkrita Pracharishyati तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत। ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ। तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः। मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः. I'm sorry that we had started something. It has not. Okay, so the last verses, though the time is up, we will complete the chapter. Shobha ji, Lalita ji. Lalita ji. समाक्षरैश्चतुर्भिर्यः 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 पादैर्गीतो महर्षिणा पादैर्गीतो महर्षिणा पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद् भूयः सोऽनुव्याहरणाद् भूयः सोऽनुव्याहरणाद् भूयः श्लोकश्लोकत्वमागतः श्लोकश्लोकत्वमागतः शोकश्लोकत्वमागतः समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद् भूयः शोकश्लोकत्वमागतः सोऽनुव्याहरणाद् भूयः श्लोकश्लोकत्वमागतः सोऽनुव्याहरणाद् भूयः शोकश्लोकत्वमागतः समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद् भूयः शोकश्लोकत्वमागतः समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद् भूयः श्लोकश्लोकत्वमागतः Shloka, not shloka. सोऽनुव्याहरणाद् भूयः शोकश्लोकत्वमागतः His sorrow was so much that shoka that came out as verse. Valmiki's sorrow was so much that got a tune of the verse. 640 is for the Daily Gita La Hasbaz. So Brahmaji is saying that because of his anugraha only such kind of a tune or a verse has come out. So you please compose the entire Ramayana. So his shoka has come out as shloka. So that the entire Ramayana, why we find it simple in that Sanskrit and all, it was Valmiki ji's that grief, that seeing that crane who was mating, in that grief, who got separated, from that he got that tune. And then Anugraha of Brahmaji has come and he is making that Ramayana out of that shoka which he was dwelling upon. Brahmaji sitting in front of him, but instead of him, he's thinking of the cranes. And from that grief came out and Brahmaji blessed him. Samaksharaishchaturbhiryah padairgito maharshina sonuvyaharaṇād bhūyah shokashlokattvamāgatah tasya buddhiryanjāta तस्य बुद्धिरियञ्जाता तस्य बुद्धिरियञ्जाता महर्षेर्भावितात्मनः महर्षिर्भावितात्मनः महर्षेर्भावितात्मनः स्नौ रामायणं काव्यम्। Is it Kritsnam or is it Snam? It's Kritsnam Ramayanam. Kritsnam. Okay. Kritsnau Ramayanam Kavyam. कृत्स्नौ रामायणं काव्यम् ईदृशः करवाण्यहम्. ईदृशः करवाण्यहम्. ईदृशः करवाण्यहम् तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः. तस्य बुद्धिरियं जाता महर्षिर्भावितात्मनः. Maharshe, you are saying, no, you're not saying Maharshi, right? You're using Eki matra or Eki matra for Maharshe? Is it Maharshe? I'm using Maharshir. No, not E, Eki matra. Maharsher. Okay, I'll do that again then. Thank you. Tasya buddhiriyan jata maharshir-bhavitatmanah. Yes. तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः Kritsnau Ramayanam Kavyam ईदृशः करवाण्यहम्. Kritsnau Ramayanam Kavyam ईदृशः करवाण्यहम्. कृत्स्नौ रामायणं काव्यम् ईदृशः करवाण्यहम् तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः. कृत्स्नौ रामायणं काव्यम् ईदृशः करवाण्यहम्. तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः कृत्स्नौ रामायणं काव्यम् ईदृशैः करवाण्यहम् तस्य बुद्धिरियं जाता महर्षेर्भावितात्मनः. कृत्स्नौ रामायणं काव्यम् ईदृशः करवाण्यहम्. Tune changes, the syllables are more in a pada now. उदारवृत्तार्थपदैर्मनोरमैः. उदारवृत्तार्थपदैर्मनोरमैः. उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान्. तदास्य रामस्य चकार कीर्तिमान्. तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनः. समाक्षरैः श्लोकशतैर्यशस्विनः. समाक्षरैः श्लोकशतैर्यशस्विनः. यशस्करं काव्यमुदारदर्शनः. यशस्करं काव्यमुदार Sorry, I couldn't get that last word. यशस्करं काव्यमुदारदर्शनः. यशस्करं काव्यमुदारदर्शनः. यशस्करं काव्यमुदारदर्शनः. यशस्करं काव्यमुदारदर्शनः. उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान्. उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान्. उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान्. समाक्षरैः श्लोकशतैर्यशस्विनः यशस्करं काव्यमुदारदर्शनः. समाक्षरैः श्लोकशतैर्यशस्विनः यशस्करं काव्यमुदारदर्शनः. समाक्षरैः श्लोकशतैर्यशस्विनः यशस्करं काव्यमुदारदर्शनः. उदारवृत्तार्थपदैर्मनोरमैः। तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनः यशस्करं काव्यमुदारदर्शनः। Excellent. उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनः यशस्करं काव्यमुदारदर्शनः। Very good. उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनः यशस्करं काव्यमुदारदर्शनः। Sachivji, please message into Daily Gita that we are little late, but we'll complete the one verse and then only we'll enter. Tadupagata samasa sandhiyogam. Tadupagata samasa sandhiyogam. Tadupagata samasa sandhiyogam. Samamadhuropanatarthavakyabadham. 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 Raghuvaracharitam munipranitam. Raghuvaracharitam munipranitam. Raghuvaracharitam munipranitam. Dashashirasascha vadhannishamayadhvam. Dashashirasascha vadhannishamayadhvam. Dashashirasascha vadhannishamayadhvam. Tadupagata samasa sandhiyogam samamadhuropanatarthavakyabadham. Tadupagata samasa sandhiyogam samamadhuropanatarthavakyabadham. Tadupagata samasa sandhiyogam samamadhuropanatarthavakyabadham. Raghuvaracharitam munipranitam dashashirasascha vadhannishamayadhvam. Raghuvaracharitam munipranitam dashashirasascha vadhannishamayadhvam. Raghuvaracharitam munipranitam dashashirasascha vadhannishamayadhvam. Om Tat Sat इत्यार्षे श्रीमद् रामायणे. Om Tat Sat इत्यार्षे श्रीमद् रामायणे. Om Tat Sat इत्यार्षे श्रीमद् रामायणे. वाल्मीकीये आदिकाव्ये. वाल्मीकीये आदिकाव्ये. वाल्मीकीये आदिकाव्ये. बालकाण्डे द्वितीयः सर्गः। हरिः ओम्। बालकाण्डे द्वितीयः सर्गः। हरिः ओम्। बालकाण्डे द्वितीयः सर्गः। हरिः ओम्। From the full verse till here. I've forgotten the tune, Varshaji. Tadupagata samasa sandhiyogam samamadhuropanatarthavakyabadham. Tadupagata samasa sandhiyogam samamadhuropanatarthavakyabadham Raghuvaracharitam munipranitam dashashirasascha vadhannishamayadhvam. Om Tat Sat इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः। हरिः ओम्। हरिः ओम्। तदुपगत समास संधियोगं सममधुरोपनतार्थवाक्यबद्धं। रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वदन्निशामयध्वम्। Om Tat Sat. ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः। हरि ओम तत्सत्। Very good. तदुपगत समास सन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम्। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः। हरिः ओम। Jai Shri Ram. With his grace, we completed even the second sarga. Please do go and read back the meaning, how the Ramayana was composed, why he is Adikavya, what all components he did, and why it is so joyous, and how it is simple, and how that language he has made. It's all coming in this sarga. First sarga was the entire Ramayana we did. The second sarga, now from the beginning, the story has started. How Valmiki sat, how Brahmaji appeared, how Valmiki's thoughts were in the crane, then what he uttered came, his grief came out as words. Brahmaji blessed that. He said it was by his grace that has happened. Then he said you should do the story of the Raghukula, and then the entire thing. Then how the verses he composed, they were how simplistic, how madhura they were, the sandhi, the samasas, the simplicity, and the joy of that verse. And that's why he's Adi Kavya, and he's the Kokila. It's a simple, and that's why the Ramayana is, he has made it so approachable. So this chapter, by his grace, by Ramji's Krupa, on that first week of celebration of Prana Pratishtha, he has empowered us to complete it. If any doubts, we can discuss. Otherwise, we can go for the closing prayers. Clear? We can mute yourselves. We can complete it. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om Shri Sita Ramachandrarpanamastu. Hari Om everyone. See you all next Sunday with a new chapter. Hari Om. Jai Shri Ram. Thank you, Guruji. Hari Om Varshaji. Hari Om. Thank you. Thank you, ma'am. Thank you, Dhanush. Well done. Well done. Good going. Don't leave the class. You would get it all. Let's join Daily Gita. Hari Om. Thank you. Hari Om Varshaji. Hari Om. Hari Om ji.